जय जय श्री स्वामी समर्थ. नमस्कार, मी जयश्री, जयश्रीज लाईफस्टाईल या युट्यूब चॅनेलमध्ये मी आपले स्वागत करते. तर 3 मार्च रोजी चंद्रग्रहणाच्या काळामध्ये मंत्र जप करायचा आहे आणि हा मंत्र जप करणं हे अत्यंत शुभ आणि फळदायी असतं. ह्या वेळात मध्ये केलेल्या मंत्राची जी ऊर्जा असते ती अधिक प्रभावी असते, त्यामुळे ह्या काळामध्ये मंत्र जाप अवश्य करावा. तर मी पुढे एक मंत्र दिलेला आहे आणि डिस्क्रिप्शन मध्ये सुद्धा तो मंत्र लिहिलेला आहे, तर तुम्ही अवश्य याचा लाभ घ्या. ग्रहण चालू झाल्यापासून ग्रहण संपेपर्यंत ह्या मंत्राचा जप करा. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः. ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हर्ये परमात्मने प्रणताः क्लेशनाशाय गोविंदाय नमो नमः।